श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डं सप्तत्रिंशः सर्गः। सा सीता वचनं श्रुत्वा पूर्णचन्द्रनिबानना हनुमन्तम् उवाचेदं धर्मार्थसहितं वचः। अमृतं विषसं वृक्तं त्वया वानरभाषितं यच्च नान्यमना रामो यच्च शोकपरायणः। ऐश्वर्ये वा सुविस्तीर्णे व्यसने वा सुदारुणे रञ्च्वेव पुरुषं बद्धा बद्ध्वा कृतान्तः परिकर्षति। विधिर्नूनमसंहार्यः प्राणिनां प्लवगोतम सौमित्रीं मां च रामं च व्यसनैः पश्य मोहितान्। शोकस्यास्य कथं पारं राघवो विधि अधिगमिष्यति। प्लवमानः परिक्रान्तो हतनौ सागरे यताः यथा राक्षसानां वधं कृत्वा सूदयित्वा च रावणं लङ्कामुन्मतितां कृत्वा कदा द्रक्ष्यति मां पतिः। स वाच्यः सत्वरस्वेति यावदेव न पूर्यते अयं संवत्सरकालस्य तावद्धि मम जीवितम्। वर्तते दशमो मासो द्वौ तु शेषौ प्लवङ्गम रावणेन नृशंसेन समयो यः कृतो मम। विभीषणेन च भ्रात्रा मम निर्यातनं प्रति अनुनीतः प्रयत्नेन न च तत्कुरुते मतिं। मम प्रतिप्रदानं हि रावणस्य न रोचते रावणं मार्गते सङ्ख्ये मृत्युकालवशङ्गतं। ज्येष्ठा कन्या कला राम विभीषणसुता कपे तथा ममैतशाख्यातं मात्रा प्रहितया स्वयम्। अविन्द्यो नाम मेधावी विद्वान् राक्षसपुङ्गवः धृतिमान् शीलवान् वृद्धो रावणस्य सुसम्मतः। रामक्षयम् अनुप्राप्तं राक्षसां प्रत्यचोदयत् न च तस्य स दुष्टात्मा शृणोति वचनं हितम्। अशंसेयं हरिश्रेष्ठ क्षिप्रं मां प्राप्स्यते पतिः। अन्तरात्मा हि मे शुद्धस्तस्मिंश्च बहवो गुणाः। उत्साहः पौरुषं सत्त्वमान् नृशंस्यं कृतज्ञता। विक्रमश्च प्रभावश्च सन्ति वानर राघवे चतुर्दशसहस्राणि राक्षसानां जघानयः। जनस्थाने विना भ्रात्रा शत्रुकस्तस्य नोद्विजेत् न स शाक्यस्तुलयितुं व्यसनैः पुरुषशभः। अहं तस्यानुभावज्ञा शक्रस्यैव पुलोमजा शरजालां शुमाञ्चूरः कपे रामदिवाकरः। शत्रुरक्षोमयं तोयम् उपशोच्यं नयिष्यति इति सञ्जल्पमानां तां रामार्थे शोककर्षिताम्। अश्रुसम्पूर्णवदनाम् उवाच हनुमान् कपिः। श्रुत्वैव च वचो मह्यं क्षिप्रमेष्यति राघवः चमूं प्रकर्षन् महतीं हर्युक्षगणसङ्कुलाम्। अथवा मोचयिष्यामि त्वामद्यैव स राक्षसात् अस्माद् दुःखादुपारोह मम पृष्ठम मनिन्दिते। त्वां तु पृष्ठगतां कृत्वा सन्तरिष्यामि सागरं शक्तिरस्ति हि मे वोढुं लङ्कामपि स रावणाम्। अहं प्रश्रवणस्थाय राघवायाद्य मैथिली प्रापयिष्यामि शक्राय हव्यम् हुतमिवानलः। द्रक्ष्यस्यद्यैव वैदेही राघवं सह लक्ष्मणं व्यवसाय समायुक्तं विष्णुं दैत्यवधेयथा। त्वद्दर्शनकृतोत्साहम् आश्रमस्थं महाबलं पुरन्दरमिवासीनं नगराजस्य मूर्धनि पृष्ठमारोह मे देवी मा विकाङ्क्षस्व शोभते। योगमन्विच्छरामेण शशाङ्केनैव रोगिणी कथयन्तीव रोहिणी
योगमन्विच्छरामेण शशाङ्केनेव रोहिणी कथयन्तीव शशिना सङ्गमिष्यसि रोहिणी मृत्युष्टमधिरारोहत्वं तराकाशं महार्णवम् नहि मे सम्प्रयातस्य त्वामितो नयतोऽङ्गणे अनुगन्तुं गतिं शक्ता सर्वे लङ्कानिवासिनः यतैवाहमिव प्राप्तस्तथैवाहमसंशयम् यास्यामि पश्य वै देहि त्वामुद्यम्य विहायसं मैथिली तु हरिश्रेष्ठात् श्रुत्वा वचनमद्भुतं हर्ष विस्मित सर्वाङ्गी हनुमन्तम् अथाब्रवीत् हनुमन् दूरमध्वानं कथं मां नेतुमिच्छसि तदेव खलु ते मन्ये कपित्वं हरियूथप कथं चाल्पशरीरस्त्वं मामितो नेतुमिच्छसि सकाशं मानवेन्द्रस्य भर्तुर्मे प्लवगर्षभ सीतायास्तु वच श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान् नवं परिभवं कृतं न मे जानाति सत्त्वं वा प्रभावं वासि ते क्षणा तस्मात् पश्यतु वैदेहि यद्रूपं मम कामतः इति सञ्चिन्त्य हनुमांस्तदा अप्लवग सत्तमः दर्शयामास सीताया स्वरूपमरि मर्दनः स तस्मात् पादपाद् धीमान् आप्लुत्य प्लवगर्षभः ततो वर्धितुमारेवे सीता प्रत्ययकारणात् मेरुमन्दर सङ्काशो बभौ दीप्तनलप्रभः अग्रतो व्यवतस्ते च सीताया वानरषभः हरिः पर्वत सङ्काशस्ताम्रवक्त्रो महाबलः वज्रदंष्ट्रनखो भीमो वैदेहीमिदमब्रवीत् सर्पवत वनो देशां साटप्राकारतोरणां लङ्कामिमां सनाथां वा नयितुं शक्तिरस्ति मे तदवस्थाप्यतां बुद्धिरलं देवि विकाङ्क्षया विशोकं कुरु वै देहि राघवं सह लक्ष्मणं तं दृष्ट्वा चल सङ्काशामुवाच जनकात्मजा पद्मपत्रविशालाक्षि मारुतस्यौरसंसुतम् तव सत्त्वं बलं चैव विजानामि महाकपे वायोरिव गतिश्चापि तेजश्चाग्नेरिवाद्भुतम् प्राकृतोऽन्यः कथं क्षेमां भूमिमागन्तुमर्हति उदधेरप्रमेयस्य पारं वानरयूथप जानामि गमने शक्तिं नयने चापि ते मम अवश्यं सम्प्रदार्याशु कार्यं सिद्धिरिवात्मनः जानामि गमने शक्तिं नयने चापि ते मम अवश्यं सम्प्रदार्याशु कार्यसिद्धिरिवात्मनः अयुक्तं तु कपि श्रेष्ठ मया गन्तुं त्वया सह वायुवेगसवेगस्य वेगो मां मोहयेतव अहमाकाशमासक्ता उपर्युपरि सागरं प्रपतेयं हि ते पृष्ठाद्वयो वेगेन गच्छतः पतिता सागरे चाहं तिमिनक्रजशाकुले भवेयमाशु विवशा यादसामन्न मुत्तमम् न च शक्ष्ये त्वया सार्धं गन्तुं शत्रुविनाशन कलत्रवति सन्देहस्त्वयि स्यादप्यसंशयं ह्रियमाणां तु मां दृष्ट्वा राक्षसा भीमविक्रमाः अनुगच्छेयुराधिष्ठा रावणेन दुरात्मना तैस्त्वं परिवृतः शूरै शूलमुद्गरपाणिभिः भवेत्त्वं संशयं प्राप्तो मया वीरकलत्रवान् सायुधा बहवो व्याम्नि राक्षसास्त्वं निरायुधः कथं शक्ष्यसि संयातुं मां चैव परिरक्षितुं युध्यमानस्य रक्षोभिस्ततस्तैः क्रूरकर्मभिः
प्रपतेयं हि ते पृष्टाभ्यार्था कपिसतम सत्तमम् अतरक्षांसि भीमानि महान्ति बलवन्ति च कथञ्चित् साम्पराये त्वां जयेयु कपिसत्तम अथवा मुद्यमानरय पतेयं विमुखस्य ते पतितां च गृहीत्वा मां नयेयुः पापराक्षसाः मां वा हरेयुस्त्वद् त्वद्दस्तद्विष सेयुरतापि वाम् अनवस्थौ हि दृश्येते युद्धे जयपराजयौ अहं वापि विपद्येयं रक्षोभिरभिरतर्जिता त्वत्प्रपत्नो हरिश्रेष्ठ भवेन्निष्फलयेव तु कामं त्वमपि पर्याप्तो निहन्तुं सर्वराक्षसान् राघवस्य यशो हेयि त्वया शस्तैस्तु राक्षसैः अथवा दाय रक्षांसि नसेयुः संवृते हि मां यत्र ते नाभिजानीयुर्हरयो नापि राघवः आरम्भस्तु मदर्थोऽयं ततस्तव निरर्थकः त्वया हि सह रामस्य महानागमने गुणः मयि जीवितमायत्तं राघवस्यापि यामि तौजसः भ्रातॄणां च महाबाहो तव राजकुलस्य च तौ निराशौ मदर्थं च शोकसन्तापकर्षितौ सह सर्वक्षहरि त्यक्ष्यत प्राणसङ्ग्रहं भर्तुर्भक्तिं पुरस्कृत्य रामादन्यस्य वानर नाहं स्प्रष्टुं त्वयो गात्रम् इच्छेयं वानरोत्तम यदहं गात्रसंस्पर्शं रावणस्य गता बलात् अनीशा किं करिष्यामि विना ताविव शासति यदि रामो दशग्रीवम् इह हत्वा स राक्षसं मामितो गृह्य गच्छेत तत्तस्य सदृशं भवेत् श्रुताश्च दृष्टा हि मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देव गन्धर्वभुजङ्गराक्षसा भवन्ति रामेण मया हि संयुगे समीक्ष्यतं संयतिचित्रकार्मुकं महाबलं वासवतुल्यविक्रमं सलक्ष्मणं विषहेत राघवं हुताशनं दीप्तमिवानिलेरितम् सलक्ष्मणं राघवमाजिद्मर्दनं दिशागजं मत्तमिव व्यवस्थितं सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमं शराचिशम् समेकपि श्रेष्ठ सलक्ष्मणं प्रियं सयूतपं शिप्रमोहमिहोपपादय चिराय रामं प्रतिशोककर्षितां कुरुष्व मां वानरवीरहर्षिताम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे सप्तत्रिंशः सर्गः।